ओम श्री गणेशाय नमः। श्री शिव महापुराणे द्वितीयायां रुद्र संहितायां पंचमे युद्धखंडे अथ षष्ठो अध्याय। व्यासुवाच। तस्मिन् दैत्याधिपे पौरे सभ्रातरि विमोहिते सनत्कुमार किं चासीत दाचशवाखिलं विभो। सनत्कुमार उवाच। त्रिपुरे च तथा भूते दैत्येव शिवार्चने स्त्रीधर्मे निखिले नष्टे दुराचार्य व्यवस्थिते कृतार्थ इव लक्ष्मीशो देवे सार्धमुमापतिं निवेदितुं तच्चित्रं कैलासमग्गं द्वरी तस्योपकण्ठस्थितवासो देवे स रमापति ततो भूरि स च ब्रह्मा परमेण समाधिना मनसा प्राप्य सर्वज्ञं ब्राह्मणा स हरिस्तदा तुष्टाववागिभरिष्ठाभिशङ्करं पुरुषोत्तम। विष्णुर्वाच। महेश्वराय देवाय नमस्ते परमात्मने नारायणाय रुद्राय ब्राह्मणे ब्रह्मरूपिणे। एवं कृत्वा महादेवं दण्डवत् प्रणिपत्यः जजाप रुद्रमन्त्रं च दक्षिणामूर्तिसम्भवं जले स्थित्वा सार्धकोटिप्रमितं प्रतन्मना प्रभुः संस्मरन् मनसा शम्भु स्वप्रभुं परमेश्वरं तावदेवास्तदा सर्वे तन्मनस्का महेश्वरं। देवाऊचु। नमस्वरात्मने तुभ्यं शङ्करायातिर्हारिणे रुद्राय नीलकण्ठाय चिद्रूपाय प्रचेतसे। गतिर्न सर्वदा त्वं हि सर्वपतिनिवारका त्वमेव सर्वदास्माभिर्वन्द्यो देवारिसूदना त्वमादिस्वत्वमनादिक्ष स्वानन्दक्षाक्षय प्रभु प्रकृते पुरुषस्यापि साक्षात् सृष्टा जगत्प्रभु। त्वमेव जगतां कर्ता भर्ता हर्ता त्वमेव हि ब्रह्म विष्णुर्हरो भूत्वा रजसत्त्वमोगुणा तारकोऽसि जगत्सिमन् सर्वेषामधिपो व्यय वरदो वामयो वाच्यो वाच्यवाच वार्जिता याच्यमुक्त्यर्थमीशानो योगिभिर्योगवित्तमे हृत्यपुण्डरी विवरे योगिना त्वं हि संस्थिता वदन्ति वेद सत्त्वं सन्त परब्रह्मा स्वरूपिणं भवन्त तत्त्वमित्यद्य तेजोराशिं परात्परं परमात्मानमित्याहुर्स्मने जगति यदि भो त्वमेव सर्वशर्वातं स्त्रीलोकाधिपते भव। दृष्टं श्रुतं स्तुतं सर्वं ज्ञायमानं जगद्गुरु अनोरल्पत्रं प्राहुर्महतो अपि महत्तरं सर्वतापानिपादं तत् सर्वतो क्षिरोमुखं सर्वता श्रवणघ्राणं त्वां नमामि च सर्वता सर्वज्ञं सर्वतो व्यापिन् सर्वेशर्मनावृतं विश्वरूपं विरूपाक्षं त्वां नमामि च सर्वता सर्वेश्वरं भवाध्यक्षं सत्यं शिवमनुत्तमं कोटिभास्कर सङ्काशं त्वां नमामि च सर्वता विश्वदेवमनाद्यन्त षट्त्रिशन्त कमनीश्वरं पर्वतर्कं च सर्वेषां त्वां नमामि च सर्वता पर्वतर्कं च प्रकृते सर्वस्य प्रपितामहं सर्व विग्रहमीशं हि त्वां नमामि च सर्वता। एवं वदन्ति वरदं सर्ववासं स्वयंभुवं श्रुत्यश्रुतिसारज्ञं श्रुतिसारविदक्षये अदृश्यमस्माभिर्नेकभूतं त्वया कृतं यद्वताथ लोके त्वामेव देवासुरभूसुराक्ष अन्य च वैस्था वरजङ्गमाक्ष्पहानन्यगतिं शम्भो सुरानो देववल्लभा नष्टप्रायास्त्रिपुरवृत्तो विनिहित्यासुरांक्षणात् मायया मोहितास्तेद्य भवता परमेश्वरा विष्णुना प्रोक्तयुक्त्यात् उज्झिता धर्मता प्रभो सन्तयक्त सर्वधर्माक्ष बौधागमस्समाक्षिता असंदाग्य। वशा जाता दैत्यास्ते भक्तवत्सला। सदा त्वं कार्यकर्ता हि देवानां शरणप्रद वयं ते शरणापन्ना यथेच्छसि तथा कुरु। सनत्कुमार उवाच इति स्तुत्वा महेशानं देवास्तु पुरतः स्थिता कृताञ्जलिपुटादीना आसनासनत्मूर्तया स्तुत्यैव सुरेन्द्राध्ये विष्णोजार्पयेन चेक्षरा आगच्छत् तत्र सर्वेशो वृषमारुह्य हर्षिता विष्णुमालिङ्गच्छन्दी शादवारूहा प्रसन्नधि ददर्श सुदृशा तत्र नन्दिदत्करोऽखिलान्। अथ देवान् समालोक्य कृपादृष्ट्या हरिं हरा प्रागम्भीरया वाचा प्रसन्ना पार्वतीपति। शिववाच ज्ञातं महेदं धुना देव कार्य सुरेश्वरा विष्णुमार्या बलं चैव नारदस्य च धीमता तेषां धर्मनिष्ठानां दैत्यानां देवसत्तम पुरत्रय विनाशं च करियेष्यहं न संशया। परन्तु ते महादैत्या मदुक्ता दृढमानसा अथवध्या मयैव सयुवर्याजत्यक्तवृषोत्तमा विष्णुहन्यात् परो वाथ यत्याजि जित्वृषाकृता दैत्या मद्भक्तिरहिता सर्वे त्रिपुरवासिना। इति शम्भोस्तु वचनं श्रुत्वा सर्वे दिवोकसा विमनस्का बभूवुस्ते हरीशापि मुनीश्वरा। दिवान् विष्णुमुदासीनान् दृष्ट्वा च भवकृति कृताञ्जलिपुटा शम्भु ब्रह्मा वचनं ब्रवीत्। ब्रह्मवाच न किञ्चिदित्ते पापं यस्मात् त्वं योग वित्तम परमेश परब्रह्मा सदा देवर्षि रक्षका तवैव शासनादेव मोहिता प्रेरको भवान् त्यक्त सब धर्मत्वत्पूजा पर्वध्यास्तथापि च अतस्तत्त्वया महादेव सुरऋषि प्राणरक्षका साधुना रक्षनाथार्य हन्तव्या मलेच्छ जातया राज्ञ तस्य न तत्पातं पापं विद्यते धर्मतस्तव तस्माद् रक्षेद् द्विजान् साधु न कण्टकान् वै विशोधयेत्। एवमिच्छेदिहान्यत्र राजा चेद्राज्यमात्मना प्रभुत्वं सर्वलोकानां तस्माद् रक्षस्व माचिरं। मुनीन्द्रशास्तथा यज्ञा वेदा शास्त्रदादयोऽखिला प्रजासते देव देवेश हाहं विष्णुरपि ध्रुवं देवता सार्वभौमस्त्वं सम्राट् सर्वेश्वर प्रभु परिवारस्तव वैवैष हर्यादि सङ्कलं जगत् युवराजो हरिस्तेज ब्रह्माहं ते पुरोहिता राजकार्यकर शुक्रस्त्वदाज्ञापरिपालका देवा अन्येऽपि सर्वे तव शासनयन्त्रिता स्वस्वयकार्यकरा नित्यं सत्यं सत्यं न संशया। सनत्कुमार उवाच एच्छ्रुत्वा वचस्तस्य ब्राह्मण परमेश्वर प्रत्युवाच प्रसन्नात्मा शङ्करासुरोपि सुरपोविधं। शिववाच हे ब्राह्मण यद्यं देव राजसम्राट् प्रकीर्तिता सत्प्रकारो न मे कक्षीदगृहायं यं हि प्रभु यथो नास्ति महादिव्यस्तादृक् सार्थिना सह धनुर्बाणादिकं चापि सङ्ग्रामे जयकारकं यमास्थाय धनुर्बाणान् गृहीत्वा योज्य वै मना नहि निहनिष्यामयं दैत्यान् प्रबलानापि सङ्गरे। सनत्कुमार उवाच अद्य सम्भ्रमाका देवा सेन्द्रोपेन्द्रा प्रहर्षिता श्रुत्वा प्रभोस्तदा वाक्यं नत्वा प्रोचुर्महेश्वरं। देवाऊचु वयं भवाम देवेश तत्प्रकारा महेश्वरा तथाधिकास्तव स्वामिन् सन्वदा सङ्गराय हि इत्युक्त्वा संहता सर्वे शिवेच्छामधिगम्यः पृथगुचु प्रसन्नास्ते कृताञ्जलिपुटासुरा। इति श्रीशिवमहापुराणे द्वितीयायां रुद्रसंहितायां पञ्चमे युद्धखण्डे शिवस्तुतिवर्णनं नाम षष्ठोऽध्यायः।